हरि ओं श्रीमन्नारायणीयं 79வது दशकं रुक्मिणी परिणयवर्णनं रुक्मिणी कल्याणं बलसमेत बलानुगतो भवान् पुरमगाहत भीष्मक मानितः द्विजसुतं त्वदुपागमवादिनं धृतरसा तरसा प्रणनामसा भुवनकान्तमवेक्ष्य भवत्वपुर्नृपसुतस्य निशम्य च चेष्टितम् विपुलखेदजुषां पुरवासिनां सरुदितैरुदितैरगमन्निशा तदनुवन्दितुमिन्दुमुखी शिवां विहितमङ्गलभूषणभासुरा निरगमद्भवदर्पितजीविता स्वपुरतः पुरतः सुभटावृता कुलवधूभिरुपेत्य कुमारिका गिरिसुतां परिपूज्य च सादरम् मुहुरयाचत तत्पदपङ्कजे निपतिता पतितां तव केवलम् समवलोककुतूहलसङ्कुले नृपकुले निभृतं त्वयि च स्थिते नृपसुता निरगात् गिरिजालयात् सुरुचिरं रुचिरञ्जितदिङ्मुखा भुवनमोहनरूपरुचा तदा विवशिताखिल राजकदम्बया त्वमपि देवकडाक्षविमोक्षणैः प्रमदया मदयाञ्च कृषे मनाक् क्वनु गमिष्यसि चन्द्रमुखीति तां सरसमेत्यकरेण हरन्क्षणात् समधिरोप्य रथं त्वमपाहृता भुवि ततो विततो निनदो द्विषां क्वनु गतः पशुपाल इति क्रुधा कृतरणा यदुभिश्च जिता नृपाः न तु भवानुदचाल्यत तैरहो पिशुनकैः सुनकैरिव केशरी तदनु रुक्मिणमागतमाहवे वधमुपेक्ष्य निबध्य विरूपयन् हृतमदं परिमुच्य भलोक्तिभिः पुरमया रमया सह कान्तया नवसमागमलज्जितमानसां प्रणयकौतुकजृम्भितमन्मथाम् अरमय खलु नाथ यथा सुखं रहसितां हसितां सुलसन्मुखीं विविधनर्मभिरेव महर्निशं प्रमदमाकलयन् पुनरेकदा ऋजुमथे किल वक्रगिरा भवान् भरतनोरतनोत् अतिलोलताम् तदधिकैरथलालनकौशलैः प्रणयिनीम् अधिकं सुखयन्निमाम् अयि मुकुन्द भवच्चरितानि नः प्रगदतां गदतान्तिमपाकुरु श्री गुरुवायूरप्ಪ चरणौ शरणं गोपिका जीवनस्मरणं गोविन्द गोविन्द श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।